જય શ્રી સ્વામિનારાયણ. આવો સૌ સાથે મળી ઘરે બેઠા લાભાન્વિત થઈએ. આપણ સર્વેને ભગવાન શ્રી હરિમાં પ્રીતિ થાય, તેમના સ્વરૂપની દ્રઢતા થાય. આપણું જીવન ધર્મ, જ્ઞાન, વૈરાગ્ય, ભક્તિથી સભર બને અને ભગવાન શ્રી હરિની પ્રસન્નતાના પાત્ર બનીએ. તેમજ વિશ્વ શાંતિ અને કોરોના મહામારી નિવારણ અર્થે તીર્થધામ સરદારને આંગણે ઉજવાયેલ શ્રી સ્વામિનારાયણ સંપ્રદાયના મહાન ગ્રંથરાજ શ્રીમદ સત્સંગી જીવન હોમાત્મક યજ્ઞ અનુષ્ઠાન પૂજ્ય સદ્ગુરુ સ્વામી શ્રી નિત્ય સ્વરૂપદાસજીના પાવન સાનિધ્યમાં વિદ્વાન સંતો દ્વારા સંસ્કૃત શ્લોક ગાન સાથે શાસ્ત્રોક્ત વેદોક્ત વિધિ સહ યોજાયેલ દ્વિમાસિક પાઠ પારાયણને માણીએ અને આપણે ઘરે બેઠા પુષ્પ અક્ષત વડે આહુતિ આપીએ. હરિ ઓમ સહસ્ર શીર્ષા પુરુષઃ સહસ્રાક્ષઃ સહસ્રપાત સભૂમિકૌ સર્વત્ય સ્પૃતપાત્યતિષ્ઠદશાંગુલમ પુરુષ એવેતકૌ સર્વં યદ્ભૂतं જષ્ટ ભાવ્યમ ભૂતામૃતત્વશેષાનો જતન્નેનાતિરોહતિ એતાવાનસ્ય મહિમા તો જાયાશ્ચ પુરુષઃ પાદોસ્ય વિશ્વાભૂતાનિ ત્રિપાદસ્યામૃતં દિવિ ત્રિપાદોર્ધ્વ ઉદેત પુરુષઃ પાદોસ્યેહા ભવત પુનઃ તતો વિખ્વં વ્યક્રામત્સાશનાનશને અભિ તતો વિરાડ જાયત વિરાડ મયા કૃષ્ણેન નિહતાઃ સાર્જુનેન રણેષુ યે પ્રવર્તયિષ્યન્ત્યસુરા સ્થિત્વધર્મં યદાક્ષિતો ધર્મદેવઃ તદા વક્તદ અહં નારાયણો મુનિઃ જનિષે કૌશલે દેશે ભૂમો હિ સામગો દ્વિજઃ મુનિશાપાનૃતાં પ્રાપ્તા નૃષિંસ્તાત તથોદ્ધવમ તતો વીતાસુરેભ્યોઃ સદ્ધર્મં સ્થાપયન્ સદ્ધર્મં સ્થાપયન્ બોલો સ્વામિનારાયણ ભગવાનની જય. શ્રી હરિકૃષ્ણ મહારાજની જય. શ્રી રાધારમણ દેવની જય. શ્રી લક્ષ્મીનારાયણ દેવની જય. શ્રી નરનારાયણ દેવની જય. શ્રી ગોપીનાથજી મહારાજની જય. શ્રી મદન મોહનજી મહારાજની જય. શ્રી કાષ્ટભંજન દેવની જય. અથ દ્વિતીય પ્રકરણે 49તમોऽધ્યાયः. સુવ્રત ઉવાચ સ્વામિનારાયણાય સ્વાહા. એવં મહાવિષ્ણુમખં સમાપ્ય સતોષયિત્વાખિલભૂસુરાંશ્ચ મહાસભાયાં હરિરુચ્ચપીઠ મધ્યારુહસ્ત્વે પરિપૂજ્યમાનઃ. સ્વામિનારાયણાય સ્વાહા. મર્યાદયા તત્ર ચ સન્નિવિષ્ટાન ભક્તાન શેષાન પુરુષાંશ્ચ યોષ વિલોક્ય વાચામૃતમીષ્ટયાતાન આનંદયન્નિત્થમસૌ જગાદ. સ્વામિનારાયણાય સ્વાહા. શ્રી નારાયણ મુનિરુવાચ સ્વામિનારાયણાય સ્વાહા.
भक्तः शृणुत कस्यापि प्रष्टव्यं यदि केश्चन भवत्तर्हि स मामद्य सुखेन परिपृच्छतु स्वामिनारायणाय स्वाहा। सुव्रत उवाच स्वामिनारायणाय स्वाहा। नमस्कृत्याथ तं भक्त्या सभायां तत्र संस्थितः सूरः पप्रच्छ नृपतिर्नागटङ्कपुराधिपः स्वामिनारायणाय स्वाहा। श्रोतुमिच्छामि भगवन्निहामुत्र सुखावहं राज्ञः किं सर्वकृत्येषु श्रेष्ठं तद्वक्तुमर्हसि स्वामिनारायणाय स्वाहा। सुव्रत उवाच स्वामिनारायणाय स्वाहा। इति तेन स सम्पृष्टो निजभक्तेन भूमिप ब्रह्मण्यदेवो भगवान् जगादानन्दयन् सदः स्वामिनारायणाय स्वाहा। श्रीनारायण मुनिरुवाच स्वामिनारायणाय स्वाहा। यथां पृच्छसि मां तद्वद् भीष्मं प्रपच्छ धर्मराट् भारते दानधर्मेषु श्रुत्वा राज्ञः शिबे कथं स्वामिनारायणाय स्वाहा। तमुवाच महातेजा यत्स शन्तनुनन्दनः भीष्मो धर्मभृतां श्रेष्ठस्तदहं कथयामि ते स्वामिनारायणाय स्वाहा। भीष्म उवाच स्वामिनारायणाय स्वाहा। एतद्राज्ञः कृत्यतममभिषिक्तस्य भारत ब्राह्मणानाम् अनुष्ठानम् अत्यन्तं सुखमिच्छतः स्वामिनारायणाय स्वाहा। कर्तव्यं पार्थिवेनेह तद्विद्धि भरतर्षभ श्रोत्रियान् ब्राह्मणान् वृद्ध नित्यमेवाभिपूजयेत् स्वामिनारायणाय स्वाहा। पौरान् जातपदांश्चापि ब्राह्मणास्तु बहुश्रुतान् सात्वेन भोगदानेन नमस्कारस्तथार्चयेत् स्वामिनारायणाय स्वाहा। एतत् कृत्यतमं राज्ञो नित्यमेवोपलक्षयेत् यथात्मानं यथा पुत्रांस्तथैतान् प्रतिपालयेत् स्वामिनारायणाय स्वाहा। ये चाप्येषां पूज्यतमास्तान् दृढं प्रतिपूजयेत् तेषु शान्तेषु तद्राष्ट्रं सर्वमेव विराजते स्वामिनारायणाय स्वाहा। ते पूज्यास्ते नमस्कार्या मान्यास्ते पितरो यथा तेष्वेव यात्रालोकानां भूतानामिव वासवे स्वामिनारायणाय स्वाहा। अदेवं देवतं कुर्युर्देवतं चाप्यदेवतं यमिच्छेद्यः स राजास्योद् यो नेष्ठः स परा भवेत् स्वामिनारायणाय स्वाहा। परिवादांश्च ये कुर्युर्ब्राह्मणानां चेतसः सत्यं ब्रवीमि ते राजन् विनश्येयुर्न संशयः स्वामिनारायणाय स्वाहा। ब्राह्मणा यं प्रशंसन्ति पुरुषः स प्रवर्धते ब्राह्मणेर्यः पराक्रष्टुः परा भूयात् क्षणाद्धिसः स्वामिनारायणाय स्वाहा। परिवादो द्विजातीनां न श्रोतव्यः कथञ्चन आसिताधो मुखस्तु श्रेणीं समुत्थाय व्रजेच्च वा स्वामिनारायणाय स्वाहा। न स जातो जनिष्यन् वा पृथ्व्यामिह कश्चन यो ब्राह्मण विरोधेन सुखं जीवितुमुत्सहेत् स्वामिनारायणाय स्वाहा। एते भोगैरलङ्कारैरन्यैश्चैव किमच्छकैः सदा पूज्या नमस्कारैरक्ष्याश्च पितृवन् नृपैः स्वामिनारायणाय स्वाहा। ब्राह्मणं जातिसम्पन्नं धर्मज्ञं संशितव्रतं वासयेत् गृहे राजन्न तस्मात् परमस्ति वै स्वामिनारायणाय स्वाहा। ब्राह्मणेभ्यो हविर्दत्तं प्रतिगृह्णन्ति देवताः पितरः सर्वभूतानां नैतेभ्यो विद्यते परं स्वामिनारायणाय स्वाहा। आदित्यश्चन्द्रमा वायुरापो भूरम्बरं दिशः सर्वे ब्राह्मणमाविश्य सहान्नमुपयुज्यते स्वामिनारायणाय स्वाहा। न तस्याश्नन्ति पितरो यस्य विप्रा न भुञ्जते देवाश्चाप्यस्य नाश्नन्ति पापस्य ब्राह्मणद्विषः स्वामिनारायणाय स्वाहा। ब्राह्मणेषु तु दुतुष्टेषु प्रीयन्ते पितरः सदा तथैव देवता राजन्नात्र कार्या विचारणा स्वामिनारायणाय स्वाहा। ये ब्राह्मणमुखात् प्राप्तं प्रतिगृह्णन्ति वै वचः भूमिपाला महात्मानस्तेन यान्ति पराभवं स्वामिनारायणाय स्वाहा। क्षत्रियाणां प्रतपतां तेजसा च बलेन च ब्राह्मणेष्वेव शाम्यन्ति तेजांसि च बलानि च स्वामिनारायणाय स्वाहा। जन्मनैव महाभागो ब्राह्मणो नाम जायते नमस्यः सर्वभूतानाम् अतिथिः प्रश्रुताग्रभूक् स्वामिनारायणाय स्वाहा। ब्राह्मणानां परिभवाद् असुराः सलिलेशयाः
બ્રાહ્મણાનાં પ્રસાદાચ્ચ દેવાः સ્વર્ગનિવાસિનઃ સ્વામિનારાયણાય સ્વાહા. ન બ્રાહ્મણ વિરોધેન શક્યા શાસ્તુમ વસુંધરા બ્રાહ્મણા હિ મહાત્માનો દેવાનામપી દેવતાઃ સ્વામિનારાયણાય સ્વાહા. તાન પૂજયસ્વ સતતમ દાનેન પરિચર્યયા યદિચ્છસી મહિં ભોક્તુમ ઈમાં સાગર મેખલાં સ્વામિનારાયણાય સ્વાહા. શ્રીનારાયણ મુનિર્વાચ સ્વામિનારાયણાય સ્વાહા. ઇત્થં ભીષ્મો ધર્મરાજં ગરીયો નૃપકર્મતો વિપ્રસન્માન મેવાહ સચ રાજા તથા કરોત સ્વામિનારાયણાય સ્વાહા. શ્રી કૃષ્ણો દ્વારિકાયાં ચ વિમોચ્ય સરટં નૃગમ અશિક્ષયત પ્રજાસુર તદ્વાંચાસ્યપી મુચ્છૃણુ સ્વામિનારાયણાય સ્વાહા. શ્રી કૃષ્ણ ઉવાચ સ્વામિનારાયણાય સ્વાહા. દુર્જરં બત બ્રહ્મસ્વં ભુક્તમગ્નિર્મનાગપી તેજયસોપી કિમુત રાજ્ઞામીશ્વરમાનિનાં સ્વામિનારાયણાય સ્વાહા. નાહમ હાલાહલમ મન્યે વિષમ યસ્ય પ્રતિક્રિયા બ્રહ્મ સ્વં હિ વિષમ પ્રોક્તમ નાસ્યમ પ્રતિવિધિર્ભુવિ સ્વામિનારાયણાય સ્વાહા. હિનસ્તિ વિષમત્તારં વહનિરદ્ભિઃ પ્રશામ્યતિ કુલં સમૂલં દહતિ બ્રહ્મસ્વારણિપાવકઃ સ્વામિનારાયણાય સ્વાહા. બ્રહ્મ સ્વં દુરનુજ્ઞાતમ ભુક્તમ હંતિ ત્રિપુરુષમ પ્રસહ્યતુ બલાદ ભુક્તમ દશમ પૂર્વાન દશાપરાન સ્વામિનારાયણાય સ્વાહા. રાજાનો રાજલક્ષ્મ્યાંધા નાત્મપાतं પ્રચક્ષતે નિરયં યેભિમન્યન્તે બ્રહ્મસ્વં સાધુ બાલિશાઃ સ્વામિનારાયણાય સ્વાહા. ગૃહણન્તિ યાવતઃ પાસુન ક્રંદતામશ્રુબિન્દવઃ વિપ્રાણાં યત વૃત્તિનાં વદાન્યાનાં કુટુંબિનાં સ્વામિનારાયણાય સ્વાહા. રાજાનો રાજકુલ્યાશ્ચ તાવતોબ્દાનિરંકુશાઃ કુંભીપાકેષુ પચ્યન્તે બ્રહ્મદાયાપહારિણઃ સ્વામિનારાયણાય સ્વાહા. સ્વદત્તાં પરદત્તાં વા બ્રહ્મ વૃત્તિહરેચ્ચ યેહ પષ્ટિમ વર્ષ સહસ્રાણિ વિષ્ઠાયામ જાયતે કૃમિઃ સ્વામિનારાયણાય સ્વાહા. ન મે બ્રહ્મધનં ભૂયાદ યદ્ગૃધ્વાલ્પાયુષો નરાઃ પરાજિતાશ્ચાચ્યુતા રાજ્યાદ ભવત્યુદ્વેજિનો હયઃ સ્વામિનારાયણાય સ્વાહા. વિપ્રમ કૃતાગસમપી નૈવ દ્રુહ્યત મામકાઃ જ્ઞંતમ બહુશપંતમ વા નમસ્કુરુત નિત્યશઃ સ્વામિનારાયણાય સ્વાહા. યથાહં પ્રણમે વિપ્રાન અનુકાલં સમાહિતઃ તથા નમત यूयं ચ યોન્યથા સમેદંડભાગ સ્વાહા. બ્રાહ્મણાર્થો યપહ્યતો હર્તારં પાતયત્યદઃ અનજાનન્મપી હેનમ નૃગમ બ્રાહ્મણ ગૌરીવ સ્વામિનારાયણાય સ્વાહા. શ્રીનારાયણ મુનિર્વાચ સ્વામિનારાયણાય સ્વાહા. एवं कृष्णेन नृपते शिक्षता द्वारिकौकसः तस्याज्ञायामवर्तन्त ततः प्रापुः सुखं महत् स्वामिनारायणाय स्वाहा. अतस्वत्तया नृपश्चान्यैः क्षत्रियैश्च मदाश्रितैः जनेश्च ब्राह्मणा मान्याः पूजनीया विशेषतः स्वामिनारायणाय स्वाहा. दुर्वेदा वा सुवेदा वा प्राकृताः संस्कृतास्तथा ब्राह्मणानावमन्तव्या भस्मच्छन्ना इवाग्नयः स्वामिनारायणाय स्वाहा. यथा श्मशाने दीप्तोजाः पावकोनेव दुष्यति एवं विद्वान् विद्वान् वा ब्राह्मणो देवतं महत् स्वामिनारायणाय स्वाहा. प्रचुराज्यसितोपेतैर्भक्ष्यैर्भोज्यैश्च तत्प्रियैः तोषणीया दक्षिणाभिर्ब्राह्मणा भगवत्प्रियः स्वामिनारायणाय स्वाहा. तुष्टेषु ब्राह्मणेष्वेव सन्तुष्टः कमलापतिः भवतीति मया प्रोक्तं कर्तव्यं श्रेष्ठमेव ते स्वामिनारायणाय स्वाहा. सुव्रत उवाच स्वामिनारायणाय स्वाहा. इति श्रुत्वा भगवता प्रोक्तं सुरः स भूपतिः भक्ताश्चान्येऽपि तं नत्वा तस्याज्ञायां शिरसा ददुः स्वामिनारायणाय स्वाहा. एवमानन्दयन् भक्तान् प्रत्यहं भगवान् स तु उवास नृपते मासं गोर्जरेर्बहुधार्चितः स्वामिनारायणाय स्वाहा. तत्र देशान्तरायाता भक्तास्तं प्रार्थयन् भृशं स्वस्वग्रामागमायाथ तथेत्याह सजापितान् स्वामिनारायणाय स्वाहा. सुखयितुमथो नेकग्राम स्थितान् स्वसमाश्रितान् सह मुनिगणैर्दर्भवत्या हरिनृपनिर्ययो स्वमनुचयतो दूरं भक्तान्निवार्यं पुराकसो नयनसलिलानायदेशं चरोत्तरसंज्ञकं स्वामिनारायणाय स्वाहा.
इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे द्वितीयप्रकरणे दर्भावतीपुरे महायज्ञमहोत्सवे ब्राह्मणमाहात्म्यनिरूपणनाम 49तमोऽध्यायः। स्वामिनारायणाय स्वाहा। अथ द्वितीय प्रकरणे 50तमोऽध्यायः। सुव्रत उवाच स्वामिनारायणाय स्वाहा। तत्रा भक्तः प्रतिग्रामं तस्यासंश्च नरः श्रियः सर्वांस्तान् सुखयामास तत्तद्ग्रामागतः स च स्वामिनारायणाय स्वाहा। ततो महीं समुत्तीर्य देशे काह्नम नामनि भक्तग्रामेषु निवसन् भृगुक्षेत्रमवापसः। स्वामिनारायणाय स्वाहा। एकं द्वे वा दिने स्वामी दीनार्ध चापि कुत्रचित् पक्षार्धं पक्षमेकं वा न्यवसत् कुत्रचिच्च सः। स्वामिनारायणाय स्वाहा। तत्र वसन् ग्रामे सद्धर्मं समतिष्ठिपत् सच्छास्त्रानुसृतैर्वाक्यैरुच्चखान स तद्रिपुं। स्वामिनारायणाय स्वाहा। कुत्रचित्तु महारुद्रं विष्णुयागं क्वचिन्नृप पुरश्चर्यां च गायत्र्याः श्रीसूक्तस्य च कुत्रचित्। स्वामिनारायणाय स्वाहा। विष्णुनाम सहस्रस्य श्रीनारायणवर्मणः क्वचिच्च हरिगीतायाः पुरश्चर्यामकारयत्। स्वामिनारायणाय स्वाहा। वेदपारायणं क्वापि कुत्रचिच्छत रुद्रियं श्रीमद्भागवतस्याथ पुरश्चर्यामचीकरत्। स्वामिनारायणाय स्वाहा। दशमस्कन्धमात्रस्य पुरश्चर्यां च कुत्रचित् स वासुदेहमाहात्म्यस्यापि क्वापि त्वकारयत्। स्वामिनारायणाय स्वाहा। धर्म प्रवृत्त्ये विचरन् धरायाम् उत्तीर्य रेवां तपति प्रतीरे उपागमत्सूरपुरं स राजन् स्वभक्तसम्प्रार्थित आत्मतन्त्रः। स्वामिनारायणाय स्वाहा। आयान्तमाश्रुत्य हरिं तदेव प्रत्युद्ययुर्भक्तजनाः सहर्षं वादित्रगीता ध्वनिनादिताशा यानेर्विचित्रे सह दर्शनीयैः। स्वामिनारायणाय स्वाहा। आदिश्वराख्यो नृपतेर्मात्यो भ्रात्रा समं पीलुसमाह्यवेन विचित्रवाद्यैः सह राजकीयैरभ्याययोत्यक्ततदन्यः कार्यः। स्वामिनारायणाय स्वाहा। अन्येऽपि तं शास्त्रविदो द्विजेन्द्रा अभ्याययुराजसमाश्रयाश्च पुरोपकण्ठागतमेव तं ते दृष्ट्वा प्रणेमुः सहसैव सर्वे। स्वामिनारायणाय स्वाहा। तान् मानयित्वाथ यथोचितं स्वान् हयाधिरूढः सहतेः पुरं तत् स्वप्राविशद्भूपतिवच्च पौरेर्जनैः सचित्रं परिवन्द्यमानः। स्वामिनारायणाय स्वाहा। विशालायां वाटिकायां सौधे महति शोभने भक्तास्तं वासयामासुर्यथार्हं तस्य चानुगान्। स्वामिनारायणाय स्वाहा। आतिथ्यं विदधुस्तस्य सर्वे तेथादरेण च अम्बाराममुखा विप्राश्चक्रुस्तत्सेवनं मुदा। स्वामिनारायणाय स्वाहा। फालचन्द्रो गिरिधरो गोविन्दो यादवस्तथा भिक्षाहारी मौक्तिकश्च लक्ष्मीचन्द्रो नरोत्तमः। स्वामिनारायणाय स्वाहा। भगवत्प्रमुखाश्चान्ये विशतत्सेवने रतः आसन् सफलयन्तः स्वं मानुषं जन्म भूपते। स्वामिनारायणाय स्वाहा। महालक्ष्मीश्च जीवन्ति लाडुर्देव्यादयश्च तं नार्यः पर्यचरन् प्रीत्या भक्तिमत्यः प्रतिव्रता। स्वामिनारायणाय स्वाहा। हेमेर्विभूषणैर्वस्त्रैर्विविधैश्छत्रश्चामरैः गन्धमाल्यादिभिर्भक्ताश्चक्रुस्ते पूजनं हरेः। स्वामिनारायणाय स्वाहा। भक्ष्यैर्भोज्यैश्च पक्वान्नैर्विविधैर्व्यञ्जनैस्तथा हरिं सपरिवारं ते तर्पयामासुरादरात्। स्वामिनारायणाय स्वाहा। द्वितीये नियक्षयाख्यायां तृतीयायां हरिश्च तेः अकारयत् परशुराम समर्चन महोत्सवं। स्वामिनारायणाय स्वाहा। तत्रत्य इन्द्रसेनाख्यो गवेन्द्रस्थापितो नृपः सन्मानेनातिमहता मुनिभिः सहितं हरिं
स्वामिनारायणाय स्वाहा प्रेषयित्वा वाहनानि दुर्गमानि यचात्मनः चकार महतीं पूजानुत्नवासोधनादिभिः स्वामिनारायणाय स्वाहा भक्ता भगवतो मात्या राज्ञ आदिश्वरादयः अपि पृथक् पृथक् स्वं स्वं गृहं निन्युस्तमादरात् स्वामिनारायणाय स्वाहा प्रीत्या तेऽपि महापूजां चक्रुस्तस्य सबन्धवाः अनर्घ्यवासोऽलङ्कारा नानाद्रव्यार्पणादिभिः स्वामिनारायणाय स्वाहा नारायणद्वेषिणो ये तत्रत्य वैष्णवादयः ते तु तस्य प्रतापेन किञ्चित् कर्तुं न शकिरे स्वामिनारायणाय स्वाहा भगवांस्तत्र सद्धर्मं स्थापयन् पूर्ववासिनं जहाराज्ञनतिमीरं वचोभिर्धर्म संश्रयैः स्वामिनारायणाय स्वाहा अमूल्यान्यपि वासांसि भूषणानि च सर्वशः ब्राह्मणेभ्यो ददौ प्रीत्या धनं च विपुलं प्रभुः स्वामिनारायणाय स्वाहा यत्र यत्र च हरेर्नराकृति ब्राह्मणोर्चर्मणभुद्धरातले तत्र तत्र सकलाग्रजन्मनां दुर्विधत्वमगमद्विलीनतां स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे द्वितीयप्रकरणे सूर्यपुरागमननिरूपण नाम 50तमोऽध्यायः स्वामिनारायणाय स्वाहा अथ द्वितीय प्रकरणे 51तमोऽध्यायः सुव्रत उवाच स्वामिनारायणाय स्वाहा सम्पूज्यमानोऽखिल भक्तसङ्घैर्महार्भवस्त्राभरणोपदाभिः आनन्दयस्तान् हरिरुच्चपीठे महासभायां निशसाद राजन् स्वामिनारायणाय स्वाहा तं चाभितस्त्यागिजना निषेदुर्यथोचितं तानभितो गृहस्थाः आनन्दकारुण्यभृतादृशा तान् पश्यन्नुवाचाथ सन्निष्ठिकेन्द्रः स्वामिनारायणाय स्वाहा भो भक्तसङ्घा वचनं मदीयं शृण्वन्तु सर्वे स्वहितावहं यत् यथाधिकारं निजधर्मसंस्था भजन्तु निसंशयमेव कृष्णं स्वामिनारायणाय स्वाहा स्यात् संशयः काश्चन कस्यचिच्चेत् सम्पृच्छतां मामधुना पुमांसः इति प्रभोतस्य निशम्य वाचं तं भालचन्द्रो मतिमान् पृच्छत् स्वामिनारायणाय स्वाहा भालचन्द्र उवाच स्वामिनारायणाय स्वाहा कृष्णस्य भक्तिर्भगवन् जनानाम् अशेषबन्धच्छिदिति प्रसिद्धः वर्वर्ति घण्टापथ एव भूमो तामेव पृच्छामि ततो भवन्तं स्वामिनारायणाय स्वाहा सा कीदृशी तां दृढमाश्रिता ये ते कीदृशः स्युश्च जनाधरायां प्रीतिश्च तेषामिह कीदृशी स्यात् कृष्णेऽथ कृष्णस्य च तेषु नाथ स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा श्रुत्वेति भक्तस्य तस्य वाचं जगद्गुरुर्भक्तपतिः प्रसन्नः प्रोवाच तं शास्त्ररहस्यमीशो यत्सात्वता एव विदन्ति नान्ये स्वामिनारायणाय स्वाहा श्रीनारायणमुनिरुवाच स्वामिनारायणाय स्वाहा प्रश्नस्य ते वैशवरोत्तरं तु सुदुष्करं शास्त्रविदापि नूनं प्रसादहीनेन हरेरहं तद् ब्रवीमि सर्वेऽपि निशामयन्तु स्वामिनारायणाय स्वाहा सम्प्राप्य दीक्षामिह भक्तिधर्म युक्ताद् गुरो भार्गवतीं नरः प्राक् अर्चां ततः प्राप्य तदुक्तरीत्या भक्तिं विदध्यादपतीन्द्रविष्णोः स्वामिनारायणाय स्वाहा तदीयमाहात्म्यविबोधपूर्वं
स्वभावतो वृत्तिरविच्युताया सप्रेम तस्मिन् सकलेन्द्रियाणां सा भक्तिरुक्ता नवधास्ति सापि स्वामिनारायणाय स्वाहा। विष्णोः कथायाः श्रवणं च कीर्तिस्तस्य स्मृतिश्चाङ्घ्रनिषेवणं च पूजानतीर्दास्यमनेन सख्यम् अस्मे सवर्गात्मनिवेदनं च स्वामिनारायणाय स्वाहा। उक्ता न वैते ननु भक्तिभेदः स्वशक्तितस्तैर्भजनीय ईशः नराः सकामा निजवाञ्छितार्थान् तेनाप्नुवन्ति ह्यपरे च मुक्तिं स्वामिनारायणाय स्वाहा। निष्काम भक्तिस्तु हरो प्रवृद्धा दीने दिने सिद्धिगणाद् गरिष्ठा जीवस्य कोशं जरयत्यवश्यं वैश्वानरो भुक्तमिवोदरेन्नं स्वामिनारायणाय स्वाहा। अनन्यभक्तास्तु रमापतेर्ये नेच्छन्ति कैवल्यमपि हते तु सेवारतास्तस्य तदर्थचेष्टास्तेनैव पूर्णः सततं प्रसन्नः स्वामिनारायणाय स्वाहा। एक क्रियास्ते तु समेत्य विष्णोर्भक्ताश्चरित्राण्यनुवर्णयन्ति शृण्वन्ति वा वक्तरि विद्यमाने गायन्ति च क्वापि तदेकचित्तः स्वामिनारायणाय स्वाहा। न याति तच्चिन्तनवारितक्षणो येषां सदा तन्निहितान्तरात्मनां पश्यन्ति भूमावतारमूर्तिस्ते तस्य ताभीष्ट वदन्ति सन्तः स्वामिनारायणाय स्वाहा। प्रभवति विभवो न भक्तचेत क्षणमपि चालयितुं पुरन्दरीयः हरिचरणपदात् कदापि काले किमुत तदा भुवि मानवीयभोगः स्वामिनारायणाय स्वाहा। किमिह बहु वदामि पारमेष्ठ्यं पदमणिमादिकसिद्धिजातमाप्तं प्रसभमपि च तेन दीयमानाः स्पृहयति भक्तवरः क्वचिन्न मुक्तिः स्वामिनारायणाय स्वाहा। क्वचन यदपि नास्ति भोगतृष्णा निजचरणे करतस्य तस्य चिते तदपि च वितरत्यसो महान्तं विभवममर्त्य सुदुर्लभं स्वधाम्नि स्वामिनारायणाय स्वाहा। प्रियसुतसुहृदिष्टदैवमात्मा सकलमपि हरिः यस्य पुंसः क्वचिदपि न हि तस्य कालमाया भयमभवाय यतो नृणां वपुस्तत् स्वामिनारायणाय स्वाहा। स्वतनय धनधाम लोकलज्जः सुरवरधाम गमेषणां च हित्वा भगवति दृढानुरागमाप्तो निजहृदयस्तमसो स्मरत्यखण्डं स्वामिनारायणाय स्वाहा। तपति दहति वाति भास्करोऽग्निर्मरुदभिवर्षति वास्तवश्च मृत्युः चरति जगति यद्भयात् स विष्णुर्विपद इमं परितश्च पाति नित्यं स्वामिनारायणाय स्वाहा। हृदि विधृत तदीयपादशाखा नख विधुमण्डलकान्तिशेत्य भाजि तदितर सुखगर्धनोत्थतापो न भवति तस्य यथाग्निजो बुपूरे स्वामिनारायणाय स्वाहा। विधिमुखसुरचिन्तनीयपादः स्थिरचरदेहि नियामकोऽपि कृष्णः दृढरतिरशना निबद्धपादो हृदयमहो न विहातुमस्य शक्तः स्वामिनारायणाय स्वाहा। प्रियतमा नरमान च राधिका प्रियतमो न विधिर्न च भोगिराट् भगवतो न निजापि तनुस्तथा भुवि यथा दृढभक्तिपरो नरः स्वामिनारायणाय स्वाहा। सांख्येन योगेन मखैस्तपोभिः संन्यासवेदव्रतभूरिदानैः प्रीत्यै हरेः प्राग्विहितैर्लभन्ते
ભક્તિમ તદીયામ નવધા પ્રસિદ્ધામ સ્વામિનારાયણાય સ્વાહા. તસ્યા અપીદમ પરમં ફલમ યત સ્નેહો ભવેદ ગાઢતરો હિ કૃષ્ણે યાવન્ન સસ્યાદ ભજતામ ચ તાવદ ભક્તિર્બુધેરંકુરિતેતિ બોધ્યમ. સ્વામિનારાયણાય સ્વાહા. ગાઢા સ્નેહો યદા સ્યાદ ભગવતી સુખદે ભક્તિભાજામ તદાનીમ અસ્મિન લોકે પરે વા મનસી રુચિકરમ તમ વિના સ્યાન્ન કિંચિત તત્સેવા ચિંતનાદો અપી રસિકતયા ભૂરિ કાલાપયાનમ તેષાં સ્યાદ્વાક્ષણસ્તદ રહિત ઇવ લવઃ કલ્પતામેવ યાયાત. સ્વામિનારાયણાય સ્વાહા. જાતે તદ્વિરહે વિચિત્ત વદસો ભક્તસ્તદાકારકમ વિશ્વં પશ્યતિ ભાષતે ચ તરુણ સ્તંભેન કૂઢ્યેન વા દેહં ક્વાપી તદાકૃતિમ દૃશિ દધત તચ્ચેષ્ટિતાં ચેષ્ટતે રોતિ ક્વાપી હસત્યથોન્મદ ઇવા નંદેન સંનૃત્યતિ. સ્વામિનારાયણાય સ્વાહા. હૃદિ તમ ત્વવલોક્ય કર્હિચિચ્ચ પ્રસરત પ્રેમ ભરાશુરુદ્ધ કંઠઃ અનનુસ્મૃતદેહ એવ તસ્મિન સવિલીનો બહિરેત્યથેચ્છયાસ્ય. સ્વામિનારાયણાય સ્વાહા. નહીં કેવલમિદૃશઃ પુમાંસો ભુવિ ભક્તાઃ શ્રુતવેદિનો ભવેયુઃ અબલાયપી ચાત્મધર્મ સંસ્થા ભગવત સ્નેહ ભરેણ દેવવંદ્યઃ. સ્વામિનારાયણાય સ્વાહા. અવિદઃ સુવિદોપી વિપ્રરાજો રુજશૂદ્રા અથ નીચ જાતયોપી સકલાઃ કમલાધવસ્ય તુલ્યા ઇહ સ પ્રેમ ભજન્તિ યે જનાઃ સ્વં. સ્વામિનારાયણાય સ્વાહા. અવગમ્ય તદીયયા દૃશત્વં સહસા વાપી મનોત્રયસ્ય તસ્મિન રતિમાપદ્રઢાં સમુક્ત જીવઃ પુરુષો વાસ્ત્વબલાસ્તુ વાપી ષડ્ઢઃ. સ્વામિનારાયણાય સ્વાહા. હરિસં નિરતેન ભક્તિદાર્ઢ્યં સતतं સન્નરસંગતો હિ કાર્યં હરતીતરથા દયાદિરૂપં નનુ કૃષ્ણાत् સ્વમનો યથાર્ષભં તમ. સ્વામિનારાયણાય સ્વાહા. ભજને નિરતોપ્યપક્વયોગી ચ્યુતિમાપ્નોતિ કુસંગતઃ કદાચિત વિતથા ન ભવેદ્ધરેસ્તુ ભક્તિ પુનરેત્યન્યજનુષ્ય પીયમેનમ. સ્વામિનારાયણાય સ્વાહા. અત એવ સદૈવ સાવધાનૈર મનસો વિશ્વસनं વિહાય કૃષ્ણે સુજનૈસ્વરિપું વિહાય દંભં હૃદિ વિશ્વસ્ય વિધીયતાં ચ ભક્તિઃ. સ્વામિનારાયણાય સ્વાહા. સત્યં વદેજિત નિજેન્દ્રિયશીલશાલી સૌહાર્દભાંગ નૃષુ ભવેત પ્રણમેદ્વરિષ્ઠાન દીનેષુ તત્સુખકરં પિતૃવદ્વદેચ્ચ સ્નિગ્ધો ભવેત સદૃશ સત્સુ હરેસ્તુ ભક્તઃ. સ્વામિનારાયણાય સ્વાહા. તત્પ્રેમ પાત્ર ગુરુ સત્સુ તદીય બુદ્ધિર વિદ્યાર્થરૂપકુલ જન્મ મદશ્ચ ન સ્યાત દાંતેન્દ્રિયો વ્યસનિનિઃ સ્પૃહ શાંત કામઃ પશ્યેત સદા યસદિદં જગદસ્ય ભક્તઃ. સ્વામિનારાયણાય સ્વાહા. તદ્ભક્ત શ્રિતદેશ સેવન તરત તત્કર્મ તત્પરઃ સંભૂય સ્વયમેવ વાવિતનુયાત તત્પર્વયાત્રોત્સવાન પશ્ચિદ વ્યોમયથા નિજાત્મનિ બહિશ્ચાપાવૃતં ત્વં ત્વસો પ્રાચીનાધુનિકાત્મનિષ્ઠ ગુણવદ ભક્તરીતિ શ્રયેત. સ્વામિનારાયણાય સ્વાહા. સ્ત્રીષુ સ્ત્રેણ જને વિધર્મિણી નરે પાષંડદં
शम्भोद्भटे शब्दार्थान्तरदर्शनेन विदुषी भ्रंशोद्यते धर्मतः स्वेच्छाकल्पितधर्मिणि व्यसनिनि क्रुद्धे च लोब्धे खले कामार्थे परधर्मगामिनि हरिद् द्वेषेण सज्जेत सः। स्वामिनारायणाय स्वाहा। यदि रतिसृदढानहरो भवेत् गुणगणैरपरे नृभूतेश्च किं यदि स च भगवती हतदा परेरनुदितेरुदितेरपि किं फलं। स्वामिनारायणाय स्वाहा। यदपि किञ्चन तत्प्रियकाम्यया व्रततपो नियमादिचरेन्नर भवति तत् खलु भक्तिविवर्धनं कृतमथेतरथाल्पफलं भवेत्। स्वामिनारायणाय स्वाहा। बहुजनुर्भ्रमणोत्तरलम्बितां नरतनुं समवाप्य सुरेप्सितां मतिमतामिदमेव मतेः फलं विषयतो विरतिश्च हरो रतिः। स्वामिनारायणाय स्वाहा। इह स तु यदा भक्तो रक्तः शृणोति गृह्णाति वा मधुचरितं विष्णोर्जिष्णोर्मुदा परया तदा मनसि निभृतानन्दस्यन्दस्तदात्मक उल्लसत् पुलककुलकः स्मारं स्मारं भवत्युदिदाश्रुदृक्। स्वामिनारायणाय स्वाहा। इत्थं दिव्यनराकृतेर्भगवतः कृष्णस्य भक्तिं नरा ये कुर्वन्ति मनोरथान् सफलयत् येषां स हि प्रीतिमान् ये तन्नृत्वकुतर्कितास्तदितरास् सक्ताश्च तेषु द्रुतं कामक्रोधरसादयो विदधते शार्दूलविक्रीडितं। स्वामिनारायणाय स्वाहा। प्रीत्यै हरेर्न सुरता मुनिता नृता वा विप्रत्वमाप्तजननत्रयमिष्टकर्म पूर्तं तपश्च नियमव्रतदानवृत्तं निष्ठद्मभक्तिमपहाय बहुश्रुतं च। स्वामिनारायणाय स्वाहा। अस्य ते भगवतामलभक्त्या दत्तमम्बुफलपुष्पदलादि भूरि हेमचय खाद्यविशेषान्येष पश्यन्ति दृशपि विना तां। स्वामिनारायणाय स्वाहा। अस्य ते भगवतामलभक्त्या दत्तमम्बुफलपुष्पदलादि भूरि हेमचय खाद्यविशेषान् नेष पश्यन्ति दृशापि विना तां। स्वामिनारायणाय स्वाहा। अद्य वा शतजनुर्भ्रमणान्ते सद्गतिर्न हि विना हरिभक्तिम् इत्थमेव दृढनिश्चयवान्यस्तां करोति भुवि धन्यतरः सः। स्वामिनारायणाय स्वाहा। योषिदीक्षणशरेर्हताङ्गो घोरकोपनिषिजागतरितश्च यो न मोहदृढपाशनिबद्धो भक्तिमान् प्रियतमः स हि विष्णुः। स्वामिनारायणाय स्वाहा। बाले योषिति दर्पणे निजजने रागे धने मादके जायन्ते सुधियोऽपि विह्वलतरा ओलादिनोत्क्रीडने अष्टस्वेषु तदङ्घ्रिचिन्तनरतं चित्तं नयस्योत्सरे तद्भक्त्येकरसस्य तस्य पदयोः
पांशुः सुरैरिष्यते स्वामिनारायणाय स्वाहा एतादृशाये भुवि सज्जनाः स्युः श्रीकृष्णभक्ता निजधर्मनिष्ठः मुमुक्षुभिस्ते गुरवो विधेयः पूज्याश्च तेष्वेव सुह्यत्मतिश्च स्वामिनारायणाय स्वाहा अन्यत्र ये पूज्यधियास्तु तेभ्यः सुहृद्धियो वा गुरुबुद्धयश्च तेषां पशूनां च यदन्तरं तद् द्वीपाच्चतुष्पात्वमुदस्य नान्यत् स्वामिनारायणाय स्वाहा सूरत उवाच स्वामिनारायणाय स्वाहा इति तस्य गिरं सुधायमानं श्रुतिकंसेन निपीय वैश्यवर्यः मुदितः सभृशं बभूव चान्ये मुदमापुः सकलास्तदीयभक्तः स्वामिनारायणाय स्वाहा कृष्णं विष्णुं हरिं चापि धर्मसूनुं तमेव हि जानन्तो लेभिरे तस्मिन् भक्तिदार्ढ्यं नराधिप स्वामिनारायणाय स्वाहा भगवद्भक्तमाहात्म्यं विदन्यस्तत आदरात् मुनिस्तान् पूजयामासुर्भगवन्तं इवाखिलान् स्वामिनारायणाय स्वाहा चन्दनैरक्षतैः पुष्पैर्हारैर्वस्त्रैश्च भोजनैः सम्पूज्यतांस्ते विधिवत् दण्डवत् प्रणमंस्ततः स्वामिनारायणाय स्वाहा भगवानपि भक्तानां तदादीनां पुरोकसां भक्ति स्वस्मिंस्तथा सत्सु स्थिरा दृष्ट्वा तुष्टोषः स्वामिनारायणाय स्वाहा आनन्दयन् सकलभक्तजनान् नृपेथं प्रश्नोत्तरैः परमधर्ममयैर्मुनीशः तत्रावसत्स पुरि 7 दिनानि नित्यं पाषण्डमार्गमभितो निखनन् समूलं स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे द्वितीयप्रकरणे सूर्यपुरे भगवद्भक्तिभक्तलक्षणनिरूपण नाम 51तमोऽध्यायः स्वामिनारायणाय स्वाहा बोलो स्वामिनारायण भगवाननी जय बोलो स्वामिनारायण भगवाननी जय जय सद्गुरु स्वामी प्रभु जय सद्गुरु स्वामी सहजानंद दयाळु सहजानंद दयाळु बलवंत बहुनामी प्रभु जय सद्गुरु स्वामी चरण सरोज तमारा वंदु कर जोड़ी प्रभु वंदु कर जोड़ी चरणे शीश धराथी चरणे शीश धराथी दुख नाख्या तोड़ी प्रभु जय सद्गुरु स्वामी नारायण नर भ्राता द्विज कुल तनुधारी प्रभु द्विज कुल तनुधारी पामर पतित उधार्या पामर पतित उधार्या अगणित नर नारी प्रभु जय सद्गुरु स्वामी नित्य नित्य नौतम लीला करता अविनाशी प्रभु करता अविनाशी 68 तीरथ चरणे 68 तीरथ चरणे कोटि गया काशी प्रभु जय सद्गुरु स्वामी पुरुषोत्तम प्रगटनु जे दर्शन करशे प्रभु जे दर्शन करशे काल कर्म थी छूटी काल कर्म थी छूटी कुटुंब सहित तरशे प्रभु जय सद्गुरु स्वामी
आयवसर करुणानिधि करुणा बहु कीधे वाले करुणा बहु कीधे मुक्तानंद कहे मुक्ति मुक्तानंद कहे मुक्ति सुगम करी सीधी प्रभु जय सद्गुरु स्वामी जय सद्गुरु स्वामी प्रभु जय सद्गुरु स्वामी सहजानंद दयालु सहजानंद दयालु बलवंत बहु नामी प्रभु जय सद्गुरु स्वामी। बोलो स्वामीनारायण भगवाननी जय। अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए। सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए।